पुण्याः वाचनम् ॐ शुक्लाम्बरद्रं विष्णुं ससिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये वक्रतुण्डमहाकाय सूर्यकोटिसमप्रव निर्विघ्नं गुरु मे सर्वकारे देवो सर्वकारेषु सर्वथा ॐ भोः भूर्भुवःसुवरो गुरुब्रह्मा गुरुविष्णो गुरुदेवो महेश्वरः

प्रथमे भाते जंबूदीपे भारतवर्षे भरदे मेरो दक्षिण पाशे दंडकार वर्तमे जवकारिके प्रभुवाते मध्ये इताने श्रीमते मंगलक देवदेवस्य महादेवस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य सृष्टिसम्मारत्रो भावानुग्रहकारस्य परमेश्वरसङ्ग्रहात् अस्मिन्नगरे विद्यमानानां सर्वेषां महाजनानां क्षेमस्थैर्य वीर्यवदय सूर्य आयुरारोग्य शुभनक्षत्रं शुभकर्ण शुभयोगशुभकर्ण व सलब से सेन सषताजास itu सपरीवार समयत परमेशर्यनवना मह सवा्य महा मगलकरने पनात्म मतिियावाजनम करिएगलप्यග सस्य परामुकाक्षम दत्वा य साधजत देवतावानम श्रीमस्सुरासुर मुनिवर सिद्धविद्याधर युक्षसगरगंध किंपुरशभूत प्रेत पिता सिद्धयोगिनी वीतराग ब्रह्मक्षसवीतराक्षसमलोचन नर मृग स्थावर जिंगम भूर्लोक भुवर्लोक सुवर्लोक महोलोक जनोलोक तपोलोक सत्यलोकाभिधान सप्तलोका ब्रह्माण्ड गाडाण्ड विष्टवाण्ड रुद्राण्ड अन्तरण्ड बहिरण्ड अतल वितल स्थल रसातल तलातल महातल पाताल सप्तपाताल वासुकी तक्षक कार्कोटक कुलिक शङ्खपाल कुलिकपद्म महापद्मादिष्टमहानाग महामेरुपर्वत महा देवपर्वत क्रोञ्चपर्वत उदयपर्वतनिषदपर्वतमलयपर्वत विन्ध्यपर्व कैलासादिमहापर्वताश्च

कार, स्वाहा कर्म स्वाहासत्कार सुख दुख तामस सात्विक वित्ता भूतेन्द्रिय वागत पाणीपाजोपस्थ वचन गमनाधर विसर्गानंद जिह्वाग्रण प्राणपान्यानोदानन समागकूर्म देव जनंजय इटा पिंग सुन्ना गांधारी अलंबू साहु मूलाधार स्वादिष्ठान मणिपूरक अनाथा विसुद्धि आज्ञा बाला तप ब्रह्मरंत आलाला सुमत सुसुवदाते दिश्यादस्य यव गव देये विशेषिक नैयाय का मीमांसाक सार्वक चाणक्य ब्राह्म्स वाक्ययमान सप्त रूपाश्रस्मते ऋषिकंद नित्या नित्यानंद नित्य कल्याण गंगाना त्रिलोके लोकेश्वर ध्वजारोण कल्याणमे समस्त देवता समागच्छन्ता हाँ, श्रीकंडकुंडिति चिमत भवादसंद गो दोहंच सन्ता बहुवीद बांधुवर्ण सुपूर्ण दोदुद्धा वृष्णुमृदसुमती सर्वस्था लोकाशोकान विज्ञा चिं शिवशास्त्रा शीवशास्त्रकृद ഓം ഓ ശ്രീ മണ്ലവീതി വിവിധ സങ്കപുപടരവശ്രവണാനമത പ്രണമാവസര കൂതു കാബദംബര ചട കബ സരഭസാഗമന ശ്രമരമിതുലാ ലളിതവിധ പട്ടാശുഗപ്രാശുഗജരാജവിരാജിതവിധകുലശലു സൈതസൗതമാളാമണ വിശാർമവീതികളത്തെ പരിസരോധ്യാന പരംപരാധിഡ

सङ्गीतप्रवर्तनतकणिकामणिभूतमणिप्रभाजात बालातपसपलितगुप्तिमणिमिनचन्द्रमण्डलचतुर्मुखायां दिव्यान्दरायाम् असेश्वरसेवितायां श्रीधर्मोहमत्रे अम्बा समेत श्रीस्वयं मृगासेश्वरपरमेश्वरस्य राजराष्ट्रायुररोग्यसौभाग्यबलवर्धे महोत्सवारम्भे गम्भीरमङ्गलसन्तोषणं करोमि कलशपूजां विधाय मर्णकुम्भमूले ॐ हां अनन्ताय नमः ॐ हां धर्माय नमः ॐ हां ज्ञानाय नमः ॐ वैराग्याय नमः ॐ आं ऐश्वर्याय नमः ॐ हां पद्माय नमः कुम्भपृष्ठे ॐ हां ब्रह्मणे नमः मध्ये ॐ हां विष्णवे नमः अग्रे ॐ हां रुद्राय नमः कोष्ठे ॐ मा स्कन्दाय नमः घ्राणे ॐ हां विघ्नेश्वराय नमः कण्ठे ॐ हां वसुभ्यो नमः पादयोः ॐ हां भास्कराय नमः वक्त्रे ॐ हां चन्द्रमसे नमः उभयपार्श्वयोः ॐ हां नन्दिने नमः ॐ हां हाकालाय नमः कुक्षो सप्तनदीभ्यो नमः गङ्गे च गोदावरी गोदावरीसरस्वती नर्मदे सिन्धकावेरी जलेष्मिन् सन्निधिं गुरु मध्ये ॐ वं वर्णासनाय नमः ॐ वं वर्णमूर्तये नमः नागपासतरं गृष्टं रत्तो वधुतिविग्रहं ससाङ्गदवलं ध्याये वर्णं मकरासनम् ॐ वं विद्यादेहाय नमः नेत्रेभ्यो नमः ॐ वं वर्णाय नमः इमं मे वर्णश्च्युति अवमध्या च मृडया त्वामवस्त्राचके तद्वायामि ब्रह्मणा वन्दमानस्तदा आस्ते यजमानो हविद्भिः अहेळमाने वर्णो अभेजुषं प्रदिस्थिति अस्मिन् कुम्भे सकलतीर्थाधिपतिं वर्णं ध्यायामि आवाहयामि आवानस्ताबन सन्निधानसन्निधोदन दिर्बन्धनावकुण्डन धेनो मकरमुद्रां प्रदस्य ॐ वं वर्णाय नमः पाद्यं समर्पयामि ॐ वं वरुणाय स्वधा आचमनं समर्पयामि ॐ वं वरुणाय स्वाहा अर्घ्यं समर्पयामि आपोयिष्टेन मन्त्रेण स्नानं समर्पयामि स्नानन्तरम् आचमनं समर्पयामि वस्त्रैज्ञोपवीत आभरणात् इमानि अक्षतानि समर्पयामि गन्धान्धारयामि गन्धानामुपरि हरिद्रागुणं समर्पयामि पुष्पमाला समर्पयामि

धूभमाग्रा भजामि धूरसि दोर्वदोर्वन्तं धूर्वदयोस्मान् धूर्वदितं दो ओर्वजम्भयं दोर्वामस्तं देवानामसे सस्थितमं पप्रिदमं जुस्ततमं वणितमं देवभूतमग्रविद्धा नन्द्रिमस्व मा क्वा आमित्रस्थत्वा चक्षुषा प्रेक्षे मा भेर्मासं युत्वा मा क्वारिसं दीपं दर्शयामि

वर्णायिन्मः कर्पूरताम्बुलं निवेद्यामि मन्त्रपुष्पं स्वर्णपुष्पं समर्प समस्तो समर्पयामि समस्तोपचारान् समर्पयामि अस्मिन् पुण्यावाचजपकर्मणे सर्वेभ्यो ब्राह्मणेभ्यो नमः अतदर्भान् धारयमाणः ॐ भवद्भिरनुज्ञातः पुण्याः ॐ वाच्यताम् ॐ आपः शिवा आपः सन्तु ॐ गन्धाः सुगन्धा पान्तु ॐ सुमनसः सोमनस्य मस्तु ॐ अक्षतम् अक्षतं सारित्रं चास्तु ॐ अण्वाहार्यः सोमण्वाहार्योस्तु ॐ दक्षिणाः दक्षिणा पान्तु बहुदेयं मस्तु इडा देवहूर्मनुग्ने स्वे देवासौ ऊत्तवा च प्रति मा धर्मा मा युगुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमतिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रोषेण्या आ मनुष्ये एभ्यस्तम्मा देवा अवन्तु सोभायी पितरोऽनुमतन्तु ॐ शान्तिः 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 ॐ शान्ति मनःसमाधीयतां समायितः स्मः प्रसीदन्तु भवन्तः प्रसन्नाः स्मः शान्तिः अस्तु पुष्टिः अस्तु तुष्टिः अस्तु ऋद्धिः अस्तु अविघ्नम् अस्तु आयुष्यम् अस्तु आरोग्यम् अस्तु धनधान्यसमद्भिः अस्तु गोब्राह्मणेभ्यः शुभं भवतु ऐशान्यां बहिर्देशे अरिष्टनिरसनम् अस्तु आग्नेयां यत् पावं तत्प्रतिगरम् अस्तु सर्वासंवदः सन्तु सर्वशोभनम् अस्तु शुभं कर्म अस्तु पुण्याः कालो वाच्यताम् यत्पुण्यं नक्षत्रं तटपट् कुर्वीतो वो इसं यथा वै सूर्य उदेति अद नक्षत्रं नेति यावदि तत्र सूर्यो गच्छेत् यत्र त गण्यं पश्येत् तावदि कुर्वीत् यत्कारी स्यात् पुण्याः एव कुरुते पुण्याः भवन्तो ब्रुवन्त् ॐ पुण्याहम् सुस्तिनैन्द्रो वृद्धश्रवाः सुस्तिनः पूषा विश्ववेदाः सुस्तिनस्ताक्षो अरिष्टनेमिः सुस्ति नो बृहस्पतिर्ददात् सुस्ति भवन्तो ब्रुवन्तु कर्मणे सुस्तिः हृद्ध्या स्म हव्यै नमसोऽपसत्य मित्रं देवं मित्रदे यन्नोऽस्तु अनुराधाभिधा सरस्वीराः ॐ ऋद्धिं भवन्तो ब्रवन्तो कर्मरुद्ध्यतां ऋद्धिस्समर्भिः अस्तु पुण्यासमर्भिः अस्तु शुभं कर्म अस्तु श्रीमहादेवप्रियतां प्रियतां भगवान् महादेवः भगवान्महादेवः तदिग्राविण्णोऽकारसं जिष्णोरस्यस्य वाजिनः सुरभिनो मुखाकृतप्रणायुगुंसितार्षते आपोयिष्टामयोभुवस्तानमूर्ति ददानः महेरणाय चक्षसे यो वसिवतमोरस्तस्य वाजदामे तस्मा तस्मारङ्गमामस्य आपो जनयता जनः पुण्याः वाचनम् ॐ हिरण्यवर्णासुजयपावकायासजातकस्य जातकस्य यास्मिन्द्रः अग्नेया गर्बन्धतिरे विरूपास्तान आपश्यग्स्योडा भवन्तु या सा गुम्राजावर्णो यादिमध्ये सत्यां कृते अवपस्यञ्जनाना मदश्चुदश्चुतयो या पावकास्ता न आपश्यघ्रस्यो भवन्तु या सा आन्देवाधिविकृण्वन्ति भक्षा अन्तरिक्षे भवता भवन्ति या पृथिवीपय सोदन्ति शुक्रास्तान ना भवन्तु शिवेन मा चक्षुषा पश्यतापः शिवया तनुवोपस्पृतत्त्वचं मे सर्वागुमग्निगुम्रसतो हुभै होम मय चोम मयि दोतिदत्त पवमानस्वर्जनः पवित्रेण विचर्सनिः यपोतास पुनातुमाः पुनन्त मा देवजनाः पुनन्तमनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदीत्यत् अग्ने कृत्वा कृदु गुम्रणो यत्ते पवित्रमच्यसि अग्ने विदतमन्तरा ब्रह्मतेन पुनेमहे उभाभ्या आन्देव सवितः पवित्रेण सवेण च इदं पुनीमहे वैश्वदेवे पुनति देव्यागा आत् भग्वे स्तनुवो वीतपृष्टाः यामदन्तस्सधमाध्येषु वयज्ञिश्यामपतयोररीणां वैश्वानरोस्मिभिर्वावृणातु वादप्राणिने शिरोमयोभूः द्यावापृथिवीपयसापयोभिः पितावरिग्निये मा पुनीतां बृहद्भिः सवितसृभिः वरिशिष्टैर्देवमन्मन्मभिः अग्ने दीक्षे ए पुनायिमा येन देवा, पुना देवा अपुनत येनापो दिव्यङ्कथः तेन दिव्येन ब्रह्मणा इदं ब्रह्मपुनीमहे यः पावमानीरध्येते ऋषिभिः संवृतकं रसं सर्वगुं सपूतमस्नाति सुदितं मादरिस्वना पावमानीर्यो अध्येते ऋषिभिः संवृतकं रसं तस्मै सरस्वती दुहे चीरकं सर्पिर्मधूतकं पावमाने, पावमाने स्वस्तयनेः सुद्धुगायिपयस्वतीः ऋतुभिः संवृदकं रसः ब्राह्मणे सुमृदगं हृतं पावमाने दिसन्धुनः इमं लोकमतो लोकमतोऽमुं कामा समर्थयन्दुनाः देवीर्देवैः समाभृताः पावमाने सस्तयनेः सुधुगायि कृतश्च्युतः ऋतुभिः संवृतो रसः ब्राह्मणे सुमृदकं हृतं येन देवा पवित्रेण आत्मानं पुनते सदा आ तेन सहस्रधारेण पावमान्यपुनन्तु मा प्राजापत्यं पवित्रम् सदोध्यामगं हिरण्मयम् तेन ब्रह्मविदो वयं भूतं ब्रह्मपुनीमहे इन्द्रस्वनीति सगमा पुनातु सोमः स्वस्त्या वर्णः समीत्या आ यमो राजा जादवेदप्मो मो जयन्त्यापुनात् भूर्भुवस्वः तक्षय्योरावृणीमहे गादौ यज्ञायां गादौ यज्ञवदये दैवे ए स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः उद्वन्धिगादुमे सजं सन्नो अस्तु दिपते सञ्चतुष्पते ॐ वर्णाय नमः सकलाराधने सुवर्जितं तत्वायामि प्रमोसि अस्मिन् कुम्भा सकलतीर्थादिपतिं दी वर्णं यथास्थानं प्रतिष्ठापयामि शोभनात्ते क्षेमाय पुनरागमनाय च वास्तुस्पदे प्रजिदा प्रजिदानी इति मन्त्रेण भूर्भुवस्व भूर्भुवस्व भूर्भुवःस्वः इति मन्त्रैः प्रोक्षणं कुर्यात् सर्वत्र सम्प्रोक्ष्य इति पुण्यावाचनं सम्पूर्णम्